धार्मिक ग्रंथ या यूट्यूब चॅनलमध्ये आपणा सर्वांचं स्वागत आहे आजच्या व्हिडिओमध्ये आपण श्रीमद गीता अध्याय अकरावा विश्वरूप दर्शन योग या अध्यायाचं वाचन करणार आहोत या अध्यायामध्ये अर्जुनाच्या विनंतीवरून श्रीकृष्ण त्याला आपले विश्वव्यापी अनंत दिव्य विश्वरूप दाखवतात या रूपात सर्व देवता लोक कालरूपाने सर्वांचे संहार अनंत तेज आणि अखिल विश्वाचे एकात्म स्वरूप प्रकट होते हे दर्शन पाहून अर्जुन भयभीत आणि स्तंभित होतो आणि शेवटी द्विभुज सौम्य कृष्ण रूपाची विनंती करतो श्रीकृष्ण समजावतात की असे विश्वरूप फक्त भगवत भक्ती योग आणि दिव्य दृष्टीमुळेच पाहता येते विश्वरूप दर्शन योगातून भगवंताचे परमात्मा स्वरूप सर्वव्यापी सत्ता आणि जगातील प्रत्येक गोष्ट भगवंताच्या अधीन असल्याचा संदेश मिळतो चला तर सुरू करूयात गीता अध्याय अकरावा श्री परमात्मने श्रीमद्भवता अथैकादशोऽध्यायः अर्जुन उवाच मदनुग्रहाय परमं गुह्यमाध्यात्मसज्ञोक्तं वचस्तेन मोहोयं विगतो मम भवाप्ययो हि भूतानां श्रुतौ विस्तरशो मया त्वत्तकमलपत्राक्ष महात्म्यमपि चाव्ययम् मात्मानं परमेश्वर द्रष्टुमिच्छामि ते रूप मैश्वरं पुरुषोत्तम मन्यसे यदि तच्छक्यं मया द्रष्टुमिति प्रभो योगेश्वर ततो मे त्वं दर्श्यात्मानमव्ययम् श्रीभगवानुवाच पश्चमे पार्थरूपाणि शतशोथसहस्रशः नानाविधानि दिव्यानि नानावरणाकृतीनि च पश्चादित्यान्वसुन् रुद्रा नश्विनौ मरुतस्तथा बहुन्यदृष्टपूर्वाणि पश्चाश्चर्याणि भारत यहैकस्थं जगत्कृत्स्नं पश्याद्य सचराचरं मम देहे गुडाकेश यच्चान्यद्द्रष्टुमिच्छसि न तु मां शक्यसे द्रष्टुमनेनैव स्वचक्षुषा दिव्यं ददामि ते चक्षुः पश्य मे योगमैश्वरम् सञ्जय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमैश्वरम् अनेकवक्त्रनयनमनेकाद्भुतदर्शनम् अनेकदिव्याभरणं दिव्यानेकोद्यतायुधम् दिव्यमाल्याम्बरधरम् दिव्यगन्धानुलेपनं सर्वाश्चर्यमयं देव मनन्तं विश्वतोमुखम् दिवि सूर्यसहस्रस्य भवेद्युगपदुत्थिता यदि भासदृशी सा स्याद् भासस्तस्य महात्मनः तत्रैकस्थं जगत्कृत्स्नम् प्रविभक्तमनेकधा अपश्यद्देवदेवस्य शरीरे पाण्डवस्तदा ततः स विस्मयाविष्टो हृष्टरो मा धनञ्जयः प्रणम्य शिरसा देवं कृताञ्जलिरभाषत अर्जुन उवाच पश्यामि देवांस्तव देवदेहे सर्वांस्तथाभूतविशेषसङ्घान् ब्रह्मानमीशं कमलासनस्थम् ऋषींश्च सर्वानुरगांश्च दिव्याम् अनेकबाहूदरवक्त्रनेत्रं पश्यामि त्वां सर्वतोऽनन्तरूपं नान्तं न मध्यं न पुनस्तवादिं पश्यामि विश्वेश्वरविश्वरूप किरीटिनं गदिनं चक्रिणं च तेजोराशिं सर्वतो दीप्तिमन्तम् पश्यामि त्वां दुर्निरीक्षं समन्ताद् दीप्तानलार्कद्वितिमप्रमेयम् त्वमक्षरं परमं वेदितव्यम् त्वमस्य विश्वस्य परं निधानम् त्वमव्ययशाश्वतधर्मगुप्ता सनातनस्त्वं पुरुषो मतो मे अनादिमध्यान्तमनन्तवीर्य मनन्तबाहुं शशिसूर्यनेत्रम् पश्यामि त्वां दीप्तहुताशवक्त्रं स्वतेजसा विश्वमिदं तपन्तं द्यावापृथिव्योरिदमन्तरं हि व्याप्तं त्वयैकेन दिशश्च सर्वाः दृष्ट्वाद्भूतं रूपमुगुरं तवेदं लोकत्रयं प्रव्यथितम् महात्मन् अमीः त्वां सुरसङ्घाविशन्ति केचिद्भीता प्राञ्जलयो गृह्णन्ति स्वस्तीत्युक्त्वा महर्षि सिद्धसङ्घा स्तुवन्ति त्वां स्तुतिभिः पुष्कलाभिः रुद्रादित्यावसवो ये च साध्या विश्वेष्विनौ मरुतश्चोष्मपाश्च वीक्षन्ते त्वां विस्मिताश्चैव सर्वे रूपं महत्ते बहुवक्त्र नेत्रम् महाबाहो बहुबाहूरुपादम् बहुदरं बहुदंश्राकरालं दृष्ट्वा लोकाप्रव्यथितास्तथाहम् नभस्पृशं दीप्तमनेकवर्णम् व्यात्ताननं दीप्तविशालनेत्रम् दृष्ट्वा हि त्वां प्रव्यथितान्तरात्मा धृतिं न विन्दामि शमं च विष्णो दंष्ट्वा करालानि च ते मुखानि दृष्ट्वैव कालानलसन्निभानि दिशो न जाने न लभे च शर्म प्रसीदेवेश जगन्निवास अमी च धृतराष्ट्रस्य पुत्रास् सर्वे सहैवावनिपालसङ्घैः भीष्मो द्रोण सहास्मदीयैरपि योधमुख्यैः वक्त्राणि ते त्वरमानाविशन्ति दंष्ट्राकरालानि भयानकानि केचिद्विलग्नादशनान्तरेषु सन्दृश्यन्ते चूर्णितैरुत्तमङ्गैः यथा नदीनां समुद्रमेवाभिमुखा द्रवन्ति तथा तवामि नरलोकवीरा विशन्ति वक्ण्यभिविज्वलन्ति यथा प्रदीप्तं ज्वलनं पतङ्गा विशन्ति नाशाय समृद्धवेगाः तथैव नाशाय विशन्ति लोकास्तवापि वक्त्राणि समृद्धवेगाः लीलीहसे ग्रसमानः समन्ताल् लोकान् समग्रान् वदनैर्ज्वलद्भिः तेजोभिरापूर्य भासस्त भासस्तोग्राप्रतपन्ति विष्णो अख्याहिमेको भवानुग्ररूपो नमोऽस्तु ते देववर प्रसीद विज्ञातुमिच्छामि भवन्तमाद्यं न हि प्रजानामि तव प्रवृत्तिम् श्रीभगवानुवाच कालोऽस्मि लोकक्षयकृत्प्रवृद्धो लोकान् समाहर्तुमिह प्रवृत्तः ऋतेऽपि त्वां न भविष्यन्ति सर्वे एवस्ति ताप्रत्यनिकेषु योधाः तस्मात्त्वमुत्तिष्ठयशोलभस्व जित्वा शत्रुन्भुं स्वराज्यं समृद्धम् मयैवैते निहता पूर्वमेव निमित्तमात्रम् भव सव्यसाचिं द्रोणञ्च भीष्मञ्च जयद्रथञ्च करणं तथान्यानपि योधवीरान् मया हतां स्वं जहिमा व्यथिष्ठा युध्यस्वजेताशिरने सपत्नान् सञ्जय उवाच एतच्छ्रुत्वा वचनम् केशवस्य कृताञ्जलिर्वेपमानकिरीटी नमस्कृत्वा भूय एवाह कृष्णम् सगद्गदम् भीतभीतप्रणम्य अर्जुन उवाच स्थाने ऋषिकेश तव प्रकीर्त्या जगत्प्रवृष्यत्यनुरजते च रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्घाः कस्माच्च तेन नमेरन्महात्मन् गरीयसे ब्रह्मणोऽप्यादिकर्त्रे अनन्तदेवेश जगन्निवास त्वमक्षरं सदसत्तत्परं यत् त्वमादिदेव त्वमस्य विश्वस्य परं निधानम् वेत्तासि वेद्यं च परं च धाम त्वया ततं विश्वमनन्तरूप वायुर्यमोऽग्निर्वरुणशशाङ्क प्रजापतिस्त्वं प्रपितामहश्च नमो नमस्तेस्तु सहस्रकृत्व पुनश्च भूयोऽपि नमो नमस्ते नमः पुरस्तादथ पृष्ठतस्ते नमोऽस्तु ते सर्वत एव सर्व अनन्तविर्यामितविक्रमस्त्वं सर्वं समाप्नोषि ततोऽसि सर्वः सखेति मत्वा प्रसभं यदुक्तं हे कृष्ण हे यादव हे सखेति अजानता अजानतामहिमानं तवेदं मया प्रमादात् प्रणयेन वापि यच्चावहासार्थमसत्कृतोऽसि विहारशय्यासनभोजनेषु एकोऽथवाप्यच्युत तत्समक्षं तत्क्षामये त्वामहमप्रमेयम् पिता श्रीलोकस्य चराचरस्य त्वमस्य पूज्यश्च गुरुर्गरीयान्न त्वत्समोऽस्त्यभ्यधिककुतोऽन्यो लोकत्रयेऽप्यप्रतिमप्रभाव तस्मात् प्रणम्य प्रणिधाय कायं प्रसादये त्वामहमीशमिड्यम् पितेव पुत्रस्य सखेव सख्यु प्रियप्रियायार्हसि देव सोढुम् अदृष्टपूर्वम् ऋषितोऽस्मि दृष्ट्वा भयेन च प्रव्यथितं मनो मे तदेव मे दर्शय देवरूपं देवेश जगन्निवास किरीटिनं गदिनं मिच्छामि त्वां द्रष्टुमहं तथैव तेनैव रूपेण चतुर्भुजेन सहस्रबाहो भव विश्वमूर्ते श्रीभगवानुवाच मया प्रसन्नेन तवार्जुनेदं रूपं परं दर्शितमात्मयोगात् तेजोमयं विश्वमनन्तमाद्यम् यन्मे त्वदन्येन न दृष्टपूर्वम् न वेदयज्ञाध्येनैर्न दानैर्न च क्रियाभिर्नतपोभिरुग्रैः एवं रूपशक्यहं रुलोके द्रष्टुं त्वदन्येन कुरु प्रवीर माते व्यथा माच विमूढभावो दृष्ट्वा रूपं घोरमिद्रुङ्ममेदम् व्यपेतभिप्रीतमना पुनस्त्वम् तदेव मे रूपमिदम् प्रपश्य सञ्जय उवाच इत्यर्जुनम् वासुदेवस्तथोक्त्वा स्वकम् रूपं दर्शयामास भूयः अश्वासयामास च भीतमेनम् भूत्वा पुनः सौम्यवपुर्महात्मा अर्जुन उवाच दृष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन इदानीमस्मि संवृत्त सचेताप्रकृतिम् गतः श्रीभगवानुवाच सुदुर्दर्शमिदं रूपं दृष्ट्वानसि मम देवाप्यस्य रूपस्य नित्यं दर्शनकाङ्क्षिणः नाहं वेदैर्न तपसा न दानेन न चेज्यया शक्य एवं विधो द्रष्टुं न मां यथा भक्त्या त्वनन्यया शक्य अहमेवं विधोऽर्जुन ज्ञातुं द्रष्टुञ्च तत्त्वेन च परन्तप मत्कर्मकृन् मत्परमो मद्भक्तः मत सङ्गवर्जितः निर्वैरः सर्वभूतेषु यः समामेति पाण्डव हरिः ओं तत्सदिति श्रीमद्भगवद्गीता सूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे विश्वरूपदर्शनयोगो नामैकादशोऽध्यायः श्रीकृष्णार्पणमस्तु श्रीगुचरणारविंदारप नमस् कुंडलि कारदार ह्रिविठ्ठल श्री ज्ञानदेव तुकार पंडरीनाथ भगवान की जय ज्ञानेश्वर महाराज की जय जगद्गु तुकार महाराज की जय सद्गु महाराज की जय सब संतन की जय